इयं आकाशवाणी प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी आदौ मुख्य वार्ताः प्रधानमन्त्री नरेन्द्र मोदी ह्यः तेलंगाना आन्ध्रप्रदेशयोः अनेकानां विकास परियोजनानां उद्घाटनं शिलान्यासं च कृतवान् हिमाचल प्रदेशे विधानसभा निर्वाचनाय भूयोऽपि 75% मतदानं जातम् केन्द्रीय गृहमन्त्री अमितशाहः प्रोक्तवान् यत् गत अष्टवर्षैः नैरन्तर्येण भारतस्य वृद्धिः विकास आर्थिक स्तरयोः संवर्धते गतदिवसे भारत कम्बोडिया देशयोः मध्ये संस्कृति वन्यजीव स्वास्थ्य चेत्येतेष् क्षेत्रेष् चत्वारि सहभागिता ज्ञापनपत्राणि हस्ताक्षरितानि अपि च क्रीडावार्तास् क्रिकेट क्रीडायाम् अद्य 20-20 विश्वचषक क्रिकेट प्रतिस्पर्धायाम् अन्त्यचक्रे पाकिस्तान इंग्लैण्डयोः मध्ये द्वन्द्वम् अद्य मेलबोर्न क्रिकेट क्रीडांगणे भविष्यति इदानीं वार्ताः विस्तरेण प्रधानमन्त्री नरेन्द्र मोदी ह्यः तेलंगाना आन्ध्रप्रदेशयोः अनेकानां विकास परियोजनानां उद्घाटनं शिलान्यासं च कृतवान् तेलंगानायाः रामागुण्डम स्थाने आयोजिते कार्यक्रमे तेन प्रोक्तं यत् वैश्विक विशेषज्ञाः अपि सहमताः सन्ति यत् भारतदेशः तृतीयायाः बृहत्तमायाः अर्थव्यवस्थायाः दिशि अग्रेसरति तेन निगदितं यत् विकसित राष्ट्रं निर्माणस्य आकांक्षया साकं आत्मविश्वासेन परिपूर्णं भारतं विश्वस्य सम्मुखे विराजमानो भवति श्रीमोदी कथितवान् यत् तेलंगानायां 10,000 कोटि रूप्यकाणां विकास परियोजनाः समारब्धाः याः राज्यस्य कृषिं वाणिज्यं च संवर्धयिष्यन्ति एतदनन्तरं प्रधानमन्त्री पेद्दापल्ली जनपदे रामागुण्डम फर्टिलाइजर्स एण्ड केमिकल्स लिमिटेड संयंत्रं राष्ट्राय समर्पितवान् हिमाचल प्रदेशे विधानसभा निर्वाचनाय भूयोऽपि 75% मतदानं जातम् गतदिवसे राज्यस्य सर्वेभ्य 68 विधानसभा आसनेभ्य मतदानं सुसम्पन्नं जातम् अवधेयं वर्तते यत् पञ्चप्रकारकाणां डाकमतपत्राणां गणना पुरस्सरं मतदान प्रतिशतं इतोऽपि वर्धयिष्यति दून विधानसभा आसने सर्वाधिकं मतदान 85.2% जातम् तत्रैव शिमलानगर विधानसभा आसने न्यूनतम 62.53% च मतदानं संजातम् दिसम्बर मासस्य 8 दिनांके मतगणना भविष्यति केन्द्रीय गृहमन्त्री अमितशाहः प्रोक्तवान् यत् गत अष्टवर्षैः नैरन्तर्येण भारतस्य वृद्धिः विकास आर्थिक स्तरयोः संवर्धते ह्यः चेन्नई नगरे इण्डिया सीमेंट्स इत्यस्य 75-वर्षग्रन्थि उत्सवे तेन समुदीरितं यत् भारतेन कोविड 19 महामार्याः कृते सूच्यौषधं विनिर्मितम् अथ वैश्विकस्तरे स्वास्थ्यक्षेत्रे अग्रणी जाता तेन यूनां प्रतिभानां विकासे असौ कथयत् यत् मातृभाषायां चिकित्सा सादृशेभ्य व्यावसायिक शिक्षाभ्य प्रदानाय राज्य प्रशासनेन प्रयासा विहितव्या गतदिवसे भारत कम्बोडिया देशयो मध्ये संस्कृति वन्यजीव स्वास्थ्य चेत्येतेष् क्षेत्रेष् चत्वारि सहभागिता ज्ञापन पत्राणि हस्ताक्षरितानि एतानि सहभागिता ज्ञापन पत्राणि भारतस्य उपराष्ट्रपतिः जगदीप धनखड़वर्यः कम्बोडिया देशस्य प्रधानमन्त्री हुनसेन इत्यनयोः मध्ये नौम पेन्ह नगरे संजाते आसियान शिखर सम्मेलने गौणरूपेण संजातायाः द्विपाक्षिक वार्तायाः परिणामस्वरूपेण समायातानि गतदिवसे विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः 21वें आसियान भारत शिखर सम्मेलने गौणरूपेण संयुक्त राष्ट्र महासचिवेन एंटोनिया गुटरेसेन इत्यनेन साकं कम्बोडिया देशस्य नौमे पेन्ह नगरे वार्ता उपवेशनं कृतवान् ध्यातव्यं यत् उपराष्ट्रपतिना जगदीप धनखड़ेन साकं आसियान शिखर सम्मेलने सम्प्राप्तः डॉ जयशंकरः आसियान सम्मेलनस्य भोजोत्सवे संयुक्त राष्ट्र अमेरिका देशस्य विदेश सचिवेन एंथनी ब्लिंकेन इत्यनेन सह अपि वार्तां कृतवान् इति वार्ताः